स्मितपरमा सनम संत मे ततः पुण्याहवाचन ଫୁଲ ସମସ୍ତେ ଅର୍ପଣ କରିଦିଅନ୍ତୁ। ॐ पुण्याहं पुण्याहं पुण्याहम् एवं अस्तु विज्ञापयामि। नवाहुति होम कर्म कर्मारम्भं रते मेतारसस्ता फलदा भवन्तु। शुभं भवतु, शुभं भवतु, शुभानि भवन्तु। तदपरः प्रथमतः श्रुतेन शुचि चतुराज्य। ॐ ऋग्वेदाय नमः, ॐ यजुर्वेदाय नमः, ॐ सामवेदाय नमः, ॐ अथर्ववेदाय नमः। ॐ समेधाग्ने दिवसदः घृतैर्मोदं। ततः पुनः श्रुतेन शुचि चतुराज्य ग्रहण। ॐ ऋग्वेदाय नमः, यजुर्वेदाय नमः, सामवेदाय नमः, अथर्ववेदाय नमः। ॐ भूतस्य मन्त्रस्य प्रजापति ऋषि गायत्री छन्द अग्नि देवता प्रायश्चित होमे विनियोगः। ସ୍ୱାହା ସମୟରେ ସମସ୍ତେ ପ୍ରଣାମ କରିବେ। ॐ ଭୋ स्वाहा। इदं अग्नये। पुनः श्रुतेन शुचि चतुराज्य ग्रहण। ॐ ऋग्वेदाय नमः, ॐ यजुर्वेदाय नमः, ॐ सामवेदाय नमः, ॐ अथर्ववेदाय नमः। ॐ भगवतस्य मन्त्रस्य प्रजापतिरे विनियोगाय। पुनः श्रुतेन शुचि चतुराज्य ग्रहण। ॐ स्वैतस्य मन्त्रस्य इदं सूर्याय। पुनः श्रुतेन शुचि चतुराज्य ग्रहण। ॐ ऋग्वेदाय नमः, ॐ यजुर्वेदाय नमः, ॐ सामवेदाय नमः, ॐ अथर्ववेदाय नमः। ॐ।